नमोऽस्तु देवी वाराही जयैङ्कारस्वरूपिणी। जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जयक्रोडास्तु वाराही देवी त्वां च नमाम्यहम्। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोः स्तम्भकरी वन्दे चित्तस्तम्भनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्यस्तम्भिनि ते नमो नमः। जगत्स्तम्भिनि वन्दे त्वां जिह्वस्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरु ते योग्नौ वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फड्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाद्याननास्तोत्रं सर्वपापविनाशनं। पठेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्यवः। महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। इति श्री आदिवाराही स्तोत्रम्। नमोऽस्तु देवी वाराही जयैङ्कारस्वरूपिणी। जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जयक्रोडास्तु वाराही देवी त्वां च नमाम्यहम्। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोः स्तम्भकरी वन्दे चित्तस्तम्भनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्यस्तम्भिनि ते नमो नमः। जगत्स्तम्भिनि वन्दे त्वां जिह्वस्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरु ते योग्नौ वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फड्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाद्याननास्तोत्रं सर्वपापविनाशनं पठेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्यवः महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। इति श्री आदिवाराही स्तोत्रम्। नमोऽस्तु देवी वाराही जयैङ्कारस्वरूपिणी। जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जयक्रोडास्तु वाराही देवी त्वां च नमाम्यहम्। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोहस्तम्भकरी वन्दे चित्तस्तम्भनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्यस्तम्भिनि ते नमो नमः। जगत्स्तम्भिनि वन्दे त्वां जिह्वस्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरुते योग्नौ वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फड्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाद्याननास्तोत्रं सर्वपापविनाशनं पठेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्यवः महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। इति श्री आदिवाराही स्तोत्रम्।